रौत्रार्हन्ति चणैर्गुण्यैः महर्षिभिरहद्दिवम् तुष्टूयमानोऽप्यगुणो विभुर्विजयते इति उत्तरार्धभागस्य मङ्गलपद्यं भवन्तः जानन्ति। तिङन्तप्रकरणस्य आरम्भे इदं मङ्गलं पद्यं दीक्षितैः निक्षिप्तम्। तत्र मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रसन्ते इति महाभाष्य उत्तरीत्या आदौ मुनित्रयं नमस्कृत्य इति मङ्गलं दीक्षितैः विहितं। मध्ये श्रौत्रार्हन्ति चणैर्गुण्यैः इति उत्तरार्धस्य इदं मङ्गलपद्यं वयमिदानीम् उत्तरार्धे स्मः। भ्वादिप्रकरणादारभ्य उत्तरार्धम् इति व्यवहरामः। उत्तरार्धस्य आरम्भे इदं मङ्गलं पद्यं पठितं। प्रायः सर्वेषाम् अत्र तिङन्तप्रकरणस्य परिचयः सम्यक् अस्ति इति अहं चिन्तयामि। यतोहि ये दशलकाराः धातुभ्यः विधीयन्ते तेषां दशानां लकाराणां परिचयः नूनं भवेत्। यतः इतः परं प्रत्ययान्ताः ये धातवः सन्ति तेभ्यः दशलकाराः यद्यपि उत्पद्यन्ते लकाराणाम् एकैकमपि रूपं प्रदर्शयितुं न शक्यते। इत्युक्ते कदाचित् रूपाणि कथ्यन्ते, बहु दीर्घरूपेषु सर्वाणि रूपाणि कथनीयानि इत्युक्ते तत्रैव कालः गच्छेत्, ज्यामितापि जायेत। तस्मात् लट्लकारस्य रूपाणि अहं कथयामि। आदौ सन्नन्ते किञ्चित् प्रथमः धातुः परिचाय्यते, चिन्ता नास्ति। अयम् उपन्यासकार्यक्रमो न, भवन्तः जानन्ति। पाठः इत्युक्ते इदानीं छात्रस्य अध्यापकस्य च मध्ये इंटराक्शन् अवश्यं भवेत्। भवताम् अध्यक्षाणां सूचनानुसारं ये प्रश्नाः सन्ति ते अन्ते प्रष्टव्याः। दीर्घोत्तरीयाः प्रश्नाः सन्ति चेत्, लघुसमाधानकाः प्रश्नाः सन्ति चेत् तदा एव प्रष्टुं शक्नुवन्ति, अथवा तत्र विलिख्यापि प्रेषयितुं शक्नुवन्ति, द्रक्ष्यामः। भगवता पाणिनिना अहं किञ्चित् अत्र अद्य आरम्भदिनम् इत्यतः किञ्चित् पीठिकारूपेण किञ्चित् वक्तव्यं भवति। अन्यथा साक्षात् सनाद्यन्ता धातवः अथवा धातोः कर्मः इति आरभ्यते चेत् क्लेशः भवेत्। तस्मात् किञ्चिदिव अहं पीठिकारूपेण कथयामि। उपद्विसहस्रं धातवः भगवता पाणिनिना उपदिष्टाः। सर्वेपि शब्दाः धातुजाः इति एकं मतं वर्तते। अव्युत्पन्नाः अपि शब्दाः सन्ति शिष्टसम्मताः। व्युत्पन्नेषु शब्देषु सर्वेपि शब्दाः धातुजाः। अतः सर्वेषां शब्दानां मूलं धातुः भवति इत्यतः उत्तरार्धे धातवः निरूपिताः। दशसु गणेषु विभक्ताः तेषां स्वभाव अनुसारेण, भाद्यदादि इत्यादि तद्विस्तरेण न कथ्यते। उपद्विसहस्रं धातून् उपदिश्यापि सः धातूनाम् इयत्ता नास्ति। इयमेव संख्या इति इयत्ता नियन्त्रयितुं न शक्यते। संख्या कुतः? वाङ्मयं बहु विस्तृतं वर्तते। समग्रं वाङ्मयं तत्र भाष्ये भगवान् पतञ्जलिः आह महान् हि शब्दस्य प्रयोगः सप्तद्वीपा वसुमती त्रयो लोकाश्चत्वारो वेदाः साङ्गाः सरहस्याः बहुधा भिन्नाः इत्यादि शब्दस्य विषयः कः इति भगवता पतञ्जलिना प्रदर्शितम्। अतः वाङ्मये विद्यमानाः सर्वेपि शब्दाः लक्षणेन सङ्गृहीतव्याः इत्युक्ते अत्यन्तं श्रमः जायते। तत्तु केवलं मनुष्यमात्रस्य न भवति। अतः पाणिनिर्भगवान् एव इति उच्यते।
पाणिनिर्भगवानेव स्वयं चन्द्रार्धशेखरः इत्यस्ति उक्तिः। तस्मात् सः अधिगतशब्दधर्मा, सर्वे शब्दाः दृश्यन्ते तस्य, सर्वान् शब्दान् अन्वाख्यातुम् उपायान् चिन्तयति। अतः उपद्विसहस्रं धातून् उपदिश्य सः अन्ते कथयति, चुरादिगणस्य अन्ते बहुलमेतन्निदर्शनम् इति। मया ये धातवः उपदिष्टाः बाहुल्येन उपदिष्टाः अन्येऽपि सन्ति इति तस्य अर्थः। तर्हि अन्येऽपि सन्ति, बहवः धातुपाठकाराः उपलभ्यन्ते, तैस्तैः धातुपाठकारैः बहवः धातवः उपदिष्टाः सन्ति। पाणिनिना ये धातवः उपदिष्टाः तदपेक्षया बहवः धातवः दृश्यन्ते। यथा उणादिषुपि व्यवस्था वर्तते अस्माकम्। उणादि प्रत्ययैः निष्पन्नाः ये शब्दाः सन्ति तेषां व्युत्पत्तिरस्ति नास्ति इति पक्षद्वयं वर्तते। तत्रापि येषां व्यवस्था अस्ति तदा रूपं दृष्ट्वा धातवः कल्पनीयाः, प्रत्ययः कल्पनीयः, शब्दस्वरूपं दृष्ट्वैव कार्यं दृष्ट्वैव अनुबन्धादिकं कर्तव्यम् इति तत्र उक्तम्। इत्युक्ते असङ्ख्याकाः शब्दाः उणादिसूत्रैः लक्षणैः निष्पाद्यन्ते। तेषु अपेक्षितः धातुः कल्पनीयः। संज्ञासु धातुरूपाणि प्रत्ययाश्च ततः परे कार्याद् विद्यात् अनुबन्धम् एतच्छास्त्रमुणादिषु इति उक्तमस्ति। तदेव भगवान् सूत्रकारः गुणादयो बहुलम् इति उक्तवान्। तत्र गुणादयो बहुलम् इति उक्तवान्। तद् बहुलग्रहणस्यैव अयं प्रपञ्चः, अयं श्लोकः कारिकारूपेण उक्तः। पश्यतु। अतः एतावन्तः एव धातवः इति तु नास्ति, अन्येपि धातवः भवितुमर्हन्ति। एतावदेव न, किन्तु प्रत्ययान्ताः धातवः अपि सन्ति। इत्युक्ते कतिचन प्रत्ययान् विधाय पुनरपि शब्दरूपाणि, धातुरूपाणि अथवा तिङन्तरूपाणि सम्पादयितुम् इच्छति सः पाणिनिः। अतः सनादयः प्रत्ययाः उपदिष्टाः। तत्र सनादयः प्रत्ययाः 12 वर्तन्ते। 12 वर्तन्ते इत्युक्ते सर्वेपि धातुभ्येव विधीयन्ते इति नास्ति। केचन प्रत्ययाः धातुभ्यः आधिक्येन धातुभ्यः विधीयन्ते प्रत्ययाः। केचन प्रातिपदिकात् विधीयन्ते, केचन सुबन्तात् विधीयन्ते इत्यपि व्यवस्था वर्तते। सन् किच् काम्य किं केशोथाचार क्युब्लिज्यङौ यथा यगाय ईयं निञ्चेति द्वादशानि सनादयः इति एकः श्लोकः प्राचीनः। एते 12 प्रत्ययाः ये सन्ति, 12 प्रत्ययान्तेभ्यः पुनः लकारादयः उत्पद्यन्ते। एतत् प्रत्ययान्तस्य धातुसंज्ञा पुनरपि विहिता सनाद्यन्ता धातवः इति सूत्रेण। तच्च सूत्रम् इतः पूर्वं पठितम् अस्माभिः। अतः पुनः धातुसंज्ञां विधाय 10 लकारान् उत्पाद्य असङ्ख्याकानि रूपाणि, तेभ्यः लकारः उत्पद्यते, कृत्प्रत्ययाः उत्पद्यन्ते। अतः बहूनि रूपाणि सम्पादयितुं शक्याः। तस्मात् मया पूर्वोक्तरीत्या वाङ्मयस्थाः सर्वेपि शब्दाः लक्षणेन सङ्ग्राह्याः इत्यतः लक्षणानि एवं निर्माति। तत्र धातोः द्वये प्रत्ययाः भवन्ति, तिङः कृतश्च। तिङ्प्रत्ययाः कृत्प्रत्ययाः द्वये प्रत्ययाः। तिङ्प्रत्ययाः 18 सन्ति। पित्तस्थि सित्थस्थ विद्वस्मस्ताताञ्च स्थासाथान्धम् इद्बहि महिम्। तत्र आत्मनेपदसंज्ञकाः 9 प्रत्ययाः,
परस्मैपदसंज्ञकाः नवप्रत्ययाः इत्येवम् आहत्य अष्टादश प्रत्ययाः सन्ति इति भवन्तः जानन्ति। धातूनाम् अथवा प्रयोगस्य स्वरूपं दृष्ट्वा आत्मनेपदिनः आत्मनेपदयोग्याः परस्मैपदयोग्याः धातवः तत्र सङ्गृहीताः। उभयपदिनः अपि सन्ति। केचन धातवः तादृशाः सन्ति येषां रूपद्वयमपि भवति। मया इदानीम् उक्तं दशसु गणेषु उपद्विसहस्रं धातवः उपदिष्टाः, तेषां स्वरूपं मया उक्तं। तत्र लकारे उत्पन्ने लस्य स्थाने तिङः विधीयन्ते 18। तत्र आत्मनेपदिनः केभ्यः भवन्ति, केभ्यो वा परस्मैपदिनो भवन्ति इति तु व्यवस्था कृता अस्ति। इतः परम् अस्माभिः प्रत्ययान्ताः धातवः द्रष्टव्याः इति कृत्वा सा व्यवस्थापि द्रष्टव्या। प्रत्ययान्तेषु धातुषु सा व्यवस्था इतः पूर्वं किञ्चित् दृष्टा, यतोहि निच् प्रकरणमस्ति। दशगण्याः अनन्तरं निच् प्रकरणं वर्तते। अथवा दशगण्यामेव स्वार्थिकचुरादयः स्वार्थिकनिजन्ताः सन्ति। निच् द्विविधः वर्तते। स्वार्थिकः निच्, प्रेरणार्थकः निच्। स्वार्थिकनिजन्ताः इत्युक्ते चुरस्तेजे चारुभ्य चुलुम्ब तावत्पर्यन्तं धातवः सन्ति, तेभ्यः निच् प्रत्ययः भवति। निच् प्रत्ययः स्वार्थे प्रेरणार्थेन चोरयति, तत्र स्वार्थे निच् प्रत्ययः अस्ति। तत्र एषा व्यवस्था वर्तते। चोरयति इत्यत्र किं परस्मैपदम् आहोस्वित् आत्मनेपदम् इति शङ्कायाम् परस्मैपदलक्षणं किमुक्तम् अस्माभिः? अनुदात्तकित आत्मनेपदम् इत्येवम् आत्मनेपदलक्षणम् उक्तम्। धातवः अनुदात्तेतः यदि भवन्ति, ङितः यदि भवन्ति, तर्हि आत्मनेपदप्रत्ययान् प्राप्तुं योग्या भवन्ति। एवं स्वरितञितः कर्तृभिप्राये क्रियाफले इत्येकं सूत्रम्। स्वरितेतः ये धातवः सन्ति, ञितश्च ये धातवः सन्ति, ते धातवः आत्मनेपदसंज्ञकान् परस्मैपदसंज्ञकांश्च उभयविधान् प्रत्ययान् प्राप्तुम् अर्हन्ति। तत् कथम् इति चेत् क्रियाफलं, क्रियाजन्यं फलमिति न उच्यते मया। क्रियाफलं यदुद्देशेन क्रियायां प्रवृत्तिः तत् क्रियायाः फलं। तत् फलं कर्तृगामी यदि भवति तदा आत्मनेपदम्, परगामी यदि भवति तर्हि परस्मैपदम् इति व्यवस्था पूर्वं कृता अस्ति। तत्र निजन्तेपि निचश्च इति सूत्रेण एषा व्यवस्था कृता। निचश्च निजन्त धातुः यः अस्ति तद्वाच्य व्यापारः यः अस्ति, तद्व्यापारे यत् फलं, यदुद्देशेन तद्व्यापारे प्रवृत्तिः तत्फलम् इति पूर्वोक्तम्। तत्फलम् आत्मगामी भवति चेत् आत्मनेपदम्, परगामी भवति चेत् परस्मैपदम्। स्वरितञ्जितः इत्यत्र एषा व्यवस्था, निजन्तधातोरपि एषा एव व्यवस्था। तस्मात् चोरयति चोरयते निजन्ताः उभयपदिनः भवन्ति। क्वचिच्च अपवादतया परस्मैपदमेव विधीयते, क्वचित् आत्मनेपदमेव विधीयते। तत्र विशेषसूत्रेण नियमः क्रियते। तत् आत्मनेपदप्रकरणे परस्मैपदप्रकरणे च अस्माभिः द्रष्टुं शक्यते। तर्हि सन्नन्ते का व्यवस्था इति चेत्, सन्नन्ते आत्मनेपदनिमित्तं किम् अस्ति? अनुदात्तेत्वं, ङित्वं, स्वरितेत्वं, ङित्वं, तत्सर्वं वक्तुं न शक्यते। कुतः? सन्न प्रत्ययः यदा क्रियते, सन्नं तस्य धातुसंज्ञा अस्ति। तत्र ङित्वं वा स्वरितेत्वं वा ङित्वं वा
अथवा अनुदात्तेत्वं वा वक्तुं न शक्यते तस्मात् आत्मनेपदनिमित्तं नास्ति इत्यतः परस्मैपदस्य योग्यः भवति सः धातुः उत्सर्गतः मया उच्यते सामान्यतः शेषात् कर्तरि परस्मैपदम् इत्युक्तम् आत्मनेपदनिमित्तहीनात् धातोः कर्तरि परस्मैपदं स्यात् इति उच्यते तस्मात् परस्मैपदं सामान्यतः प्रवर्तते किन्तु मया मध्ये मध्ये यत्र प्रसङ्गः याति तत्रैव तद् वक्ष्यते सन् प्रत्ययस्य प्रकृतिभूतः यः धातुः वर्तते सः आत्मनेपदी चेत् तर्हि सन्नन्तादपि आत्मनेपदं पूर्ववत्सनः इत्यादिसूत्राणि सन्ति अहं काले काले वक्ष्यामि केभ्यश्चित् धातुभ्यः परस्मैपदिभ्योऽपि सन् प्रत्ययः यदा उत्पद्यते तदा आत्मनेपदमेव इष्यते यथा जानाति इति परस्मैपदी वर्तते ज्ञातुमिच्छति इत्यर्थे जिज्ञासते इति आत्मनेपदमेव भवति ज्ञाश्रुस्मृदृशांसनः सापि व्यवस्था मया अग्रे वक्ष्यमाणा वर्तते अतः एतावत् किञ्चित् अस्माभिः विचिन्त्य अग्रे गन्तव्यम् इदानीं सन् प्रकरणम् आरभ्यते अतः तिङन्ते सन् प्रकरणं ग्रन्थपङ्क्तिः यथा अस्ति तथैव मया तत्क्रमेणैव पाठः क्रियते ततः सन् द्विविधः वर्तते तृतीयाध्याये पाणिनिना तृतीये चतुर्थे पञ्चमे च अध्याये प्रत्ययाः विहिताः धातुसम्बन्धिनः प्रत्ययाः सर्वेपि तृतीयाध्याये विहिताः वर्तन्ते तत्र प्रत्ययप्रपञ्चे आद्यः प्रत्ययः भवति सन् प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ स्थितौ गुप्तिच्किद्भ्यः सन् ततः प्रत्ययस्य आरम्भः सन् इत्येव आद्यः प्रत्ययः प्रत्ययप्रपञ्चे प्रथमः प्रत्ययः सः सन् किन्तु इच्छार्थे सन् इति प्रसिद्धिः वयं कथयामः सः सन् इच्छार्थे न भवति गुप्तिज्किद्भ्यः सन् गुपेर्निन्दायां तिजेः निशाने इत्येवम् अर्थः वर्तते तत्र जुगुप्सति निन्दायां भवति सन् प्रत्ययः तस्मात् सः इदानीं न विचार्यते तत्र दशकण्यामेव गुपूरक्षणे इति धातुः यत्र पठितः तत्रैव विचारः कृतः गुप्तिज्किद्भ्यः सन्निः मानेर्जिज्ञासायां कितेः व्याधिप्रतीकारादिषु अर्थेषु सन् प्रत्ययो भवति इत्यादि तत्र उक्तमेव तस्मादत्र न विव्रियते प्रकृते यः द्वितीयः सन् प्रत्ययः सः स्वीक्रियते यः इच्छायां सन् इति उच्यते इदानीं सनादिषु द्वादशसु प्रत्ययेषु सन् प्रत्ययः आद्यः श्लोके निच्चिति प्रत्ययः अग्रे वर्तते सः पूर्वमेव पठितः सिद्धान्तकौमुद्याम् इदानीं सन् विधायकं सूत्रं वर्तते धातोः कर्मणः समानकर्तृकादिच्छायां वा इति किञ्चित् फलके विलिख्य पाठयितुं यत्नः क्रियते धातोः कर्मणः समानकर्तृकात् इच्छायां वा इति पदानि सन्ति धातोः पुनरपि कथयामि धातोः कर्मणः समानकर्तृका इच्छायां वा इति पदविभागो वर्तते तत्र धातोः विधीयते सन् इति पदं तु गुप्तिज्किद्भ्यः सन् इति अनुवर्तते यः सम्बद्धनात् धातोः सन् प्रत्ययो भवति धातोः सन् प्रत्ययः भवति
इह यानि यानि पदानि सन्ति तानि द्रष्टव्यानि। धातोः इति धातुः ज्ञायते, कर्मणः इत्यस्ति, कर्मभूता इत्यर्थः। धातोः कर्मणः, कर्मणः धातोः, कर्मभूतात् धातोः, समानकर्तृकात्, इच्छायां इच्छायाम् इति पदं वर्तते, तस्य अर्थः इच्छायामर्थे अयं प्रत्ययो भवति, सन् प्रत्ययो भवति। इच्छायामर्थे सन् प्रत्ययो भवति, सनः इच्छा अर्थः इति ज्ञायते। अत्र इमानि यानि पदानि सन्ति तद्विषये किञ्चित् ज्ञातुम्। पदार्थोक्तिः वक्तव्या, विग्रहः वक्तव्यः। अत्र समानकर्तृकात् कर्मणः धातोः इति अस्ति। इदानीं समानकर्तृकात् इति पदं पश्यामः। समानः कर्ता यस्य सः समानकर्तृकः इति विग्रहः। समानः कर्ता यस्य सः, समानः कर्ता इति समान इत्युक्ते समानशब्दः वर्तते, सः प्रतियोगिनम् अपेक्षते। समानः कर्ता यस्य इत्युक्ते द्वयोः धात्वोः, धात्वोः इत्युक्ते धात्वर्थयोः व्यापारयोः कर्ता एकः एव यदा, तत्र कर्मभूतात् धातोः, कर्मभूतात् किं भवति, सन् प्रत्ययो भवति इत्यर्थः। सूत्रार्थः कथं वर्णितः अस्ति, इषि कर्मणः इत्यादि उक्तम्। इषि कर्मणः, तत्र इषि कर्म इत्युक्ते इच्छायां कर्म, कर्मभूतात् धातोः समानकर्तृकात् इत्यस्ति। समानकर्तृक इत्युक्ते कर्ता, कर्ता इत्युक्ते व्यापारस्य आश्रयः कर्ता, व्यापारवाचकस्य धातुः। तत्र समानः कर्ता यस्य धातोः, केन समानः कर्ता, मया उक्तं पूर्वं समानशब्दः प्रतियोगिनमपेक्षते इति। केन समानः कर्ता इति चेत् अत्र इच्छा इति पदस्य उपात्तत्वात् इषधातुरेव स्वीक्रियते। प्रत्यासत्तिन्यायः, यः कश्चित् धातुः न स्वीकर्तव्यः, उपस्थितः, उपस्थितत्वात् सन्निहितत्वात् इच्छायाम् इति उक्तं खलु, तस्मात् इषधातुरेव स्वीकर्तव्यः। तत्र समानकर्तकादित्युक्ते इच्छायां यः कर्ता अस्ति स एव कर्ता यस्य धातोः कर्मभूतः सः धातुर्भवेत्। इच्छायां यः कर्ता अस्ति तत्कर्तृकात् स एव कर्ता यस्य धातोः, तस्मात् धातोः सन् प्रत्ययो भवति इत्यर्थः। पुनरपि कथयामि, समानः कर्ता यस्य सः समानकर्तृकः, समानकर्तृकात् धातोः सन् प्रत्ययो भवति। समानकर्तृकः केन समानकर्तृकः इति चेत् अत्र इच्छायाम् अर्थे सन् प्रत्ययो विधीयते इति उक्तम्। तस्मात् इषिधात्वर्थव्यापारे इत्युक्ते इच्छति क्रियायां यः कर्ता अस्ति स एव कर्ता यस्य धातोः, यस्य धात्वर्थव्यापारस्य तद्व्यापारवाचकात् धातोः सन् प्रत्ययो भवति। क्लेशः न भवति इति मन्ये। सः धातुः कर्म भवेत्, इच्छते, इच्छतो किं किमस्ति, इच्छति क्रियायां कर्ता यः अस्ति स एव कर्ता यस्य धातोः, तस्मात् धातुः सन् प्रत्ययः भवति। सः धातुः इच्छते कर्मापि भवेत्, इच्छति क्रियायां कर्मापि भवेत्। एवञ्च दीक्षितैः सूत्रार्थः वर्णिते, इषिना नाम इषि धातुना, इषिना एककर्तृकात्, एकशब्दः समानार्थे वर्तते, इषिणैककर्तृकात् इषि कर्मणः इति उभयमपि अत्र दलमस्ति। इषि कर्मणः, इषिना एककर्तृकात् समानकर्तृकात् धातोः सन् प्रत्ययः भवति, तस्मिन्नर्थे इच्छायाम् अर्थे। पुस्तकं पश्यन्तु, इषि कर्मणः इषिणैककर्तृकात् धातोः
सन् प्रत्ययः वा स्यात् इच्छायाम् इत्यस्ति। तत्र अन्योपि विचारः मया वक्तव्यः। कथम् इति कर्म, कथम् इति कर्ता, इदानीम् अहम् उदाहरणे प्रतिपादयिष्यामि। ततः पूर्वं वा इति शब्दो वर्तते। यः उद्घाटनसत्रे विद्वद्भिः नरसिंहवृत्तिशास्त्रिभिः उक्तम् एतद्विषये किञ्चित् उक्तम्। पञ्चवृत्तयो वर्तन्ते। कृत् तद्धित समासैकशेष सनाद्यन्तधातुरूपाः पञ्चवृत्तयः वर्तन्ते इति उक्तम्। पञ्चसु वृत्तिषु अन्यतमा वृत्तिर्भवति सनाद्यन्तधातुरूपा वृत्तिः। वृत्तिः वृत्तिः इत्युक्ते इदानीं परार्थाभिधानं वृत्तिः इति यल्लक्षणम् अभिहितं तदेव लक्षणं स्वीकर्तव्यम्। सनाद्यन्तधातुरूपा वृत्तिः एषा। वृत्तौ सर्वत्र एकार्थी भावः अस्माभिः आश्रियते। समर्थपदविधिः इत्यनेन सङ्ग्रहः क्रियते। एकार्थी भावसामर्थ्यं, व्यपेक्षा सामर्थ्यम्, एकार्थी भावसामर्थ्यम् इति द्विविधं सामर्थ्यं समर्थः पदविधिः इत्यत्र इदम् उपपादितं वर्तते समासप्रकरणस्य आरम्भे। तत्र व्यपेक्षा सामर्थ्यम् इत्युक्ते स्वार्थपर्यवसायिनां पदानाम् आकाङ्क्षादिवशात् यः परस्परं सम्बन्धो भवति सः व्यपेक्षा सामर्थ्यम् इति उच्यते। वाक्ये तद्भवति। समासे तु अस्माभिः समासादिषु वृत्तिषु वैयाकरणैः विशिष्टा शक्तिः स्वीक्रियते। विशिष्टा शक्तिः समुदायशक्तिः स्वीक्रियते, अन्या एव शक्तिः इति। समासे खलु भिन्नैव शक्तिः पङ्कजशब्दवतो इत्यादि उक्तं पूर्वं। तद् इदानीं यथा राजपुरुष इत्यादि समासे समुदायशक्तिः एका अन्या स्वीक्रियते, एकार्थी भावसामर्थ्यं। तत् सनाद्यन्तरूपेष्वपि सनादिवृत्तावपि एकार्थी भावसामर्थ्यं स्वीक्रियते। तस्मात् वृत्तिः भवति एकार्थी भावसामर्थ्यं कदाचित् वाक्यम् इति प्रयोगभेदसम्पादनाय वाग्ग्रहणं क्रियते। तत्र पुनरपि विचारः भवति। पठितुम् इच्छति पिपठिषति इत्यस्ति उदाहरणं। पठितुम् इच्छति पिपठिषति। पिपठिषति इति सन्नन्तरूपं भवति पिपठिष इति। तत्र एकार्थी भावसामर्थ्यं वर्तते। तत्र बहिर्भूतपदार्थ अपेक्षा अस्ति चेत् पुनः सन्न भवति, वृत्तिर्न भवति इति उच्यते। यथा ह्यः उदाहृतं महान्तं पुत्रम् आत्मनः इच्छति, पुत्रम् आत्मनः इच्छति पुत्रीयति, महान्तं पुत्रम् आत्मनः इच्छति इत्यर्थे महापुत्रीयति इति नास्ति, तत्र वृत्तिः नास्ति। तद्वदत्रापि पदार्थान्तरं यदि स्वीकुर्मः, पठितुम् इच्छति पिपठिषति, पदार्थान्तरं यदि स्वीकुर्मः तर्हि न भवति, वृत्तिर्न भवति। तस्मात् वृत्त्यभावः कदाचित् वाक्यं वृत्तिर्न भवति। एकार्थीभावसामर्थ्यं यत्र स्वीक्रियते तत्र वृत्तेः पदार्थान्तर अपेक्षा भवति चेत् सामर्थ्यं न भवति इत्यतः वृत्तिर्न भवति इति एको विचारः। प्रकृते वाग्ग्रहणं किमर्थं कृतम् इति चेत् पक्षे वाक्यस्य प्रयोगः भवति। वाक्यस्य प्रयोगः वृत्तिः विकल्पेन भवति इति सूच्यते। तत्तु स्पष्टप्रतिपत्त्यर्थमस्ति। वस्तुतः एकार्थीभावसामर्थ्यं यदा विवक्ष्यते तदा पिपठिषति सन् प्रत्ययः, यदा व्यपेक्षासामर्थ्यम् इष्यते तदा वाक्यम् इति व्यवस्था अस्ति एव। तदेव बोधयितुं वाशब्दः अपूर्वार्थः न सिद्धस्यैव अर्थस्य अनुवादकः वाशब्दः। एवञ्च इशिना इच्छतिना एककर्तृकात् समानकर्तृकात् इशि कर्मणः धातोः सन् प्रत्ययः वास्या इच्छायाम् अर्थे इत्यर्थः इति सूत्रार्थः। उदाहरणमेकं पश्यामः। सूत्रार्थस्य समन्वयः तत्र क्रियते। वाक्यं किमस्ति? पठितुम् इच्छति इत्यस्ति। एतद् दृश्यते वा? फलके लिखितं दृश्यते? आम् दृश्यते गुरुजी। आम् दृश्यते।
पठितुम् इच्छति इत्यस्ति। इदानीं पश्यन्तु, इच्छति क्रिया वर्तते, पठितुम् इत्यस्ति। पठितुम् इत्येतत् पठनक्रिया अस्ति। पठितुम् इत्यतः पठ धातोः तुमुन् प्रत्ययः वर्तते। तुमुन् प्रत्ययस्य कः अर्थः? भावः इति अर्थः। भावार्थे तुमुन् प्रत्ययो भवति। भावः भावः इत्युक्ते बहवः भावाः व्याकरणे प्रसिद्धाः वर्तन्ते। को भावः अत्र विवक्षितः? यथा सिद्धावस्थापन्नः धात्वर्थः भावे इति सूत्रे पाकः रागः इत्यादौ घञ् प्रत्ययः भवति भावार्थे, सः सिद्धावस्थापन्नः धात्वर्थः उच्यते। अनन्तरं भावे लकारः विधीयते, लः कर्मणि च भावे चाकर्मकेभ्यः, अयमपि विलक्षणो भावः। अनन्तरं तस्य भावस्पतलौ इत्येवं भावः तत्र अस्ति। भावार्थे तत्र त्वप्रत्ययः त्वतलौ प्रत्ययो विधीयते, प्रकृतिजन्यबोधे प्रकारीभूतः भावः इति। अत्र भावार्थे तुमुन् प्रत्ययः विधीयते, यतोहि तुमुन्नन्तस्य अव्ययसंज्ञा वर्तते। तत्र मान्त कृतस्ति इत्यतः कृन्मेजन्तः इत्येवम् अव्ययसंज्ञा वर्तते तस्य। अतः तुमुन् प्रत्ययः भावे भवति इत्युक्ते अव्ययकृतः भावे इत्यस्ति। ये अव्ययसंज्ञकाः अव्ययसंज्ञा प्रयोजकाः कृतप्रत्ययाः सन्ति ते भावे अर्थे भवन्ति इति उक्तं सार्वधातुके इत्येति सूत्रभाष्ये। अतः को भावः अत्र इति चेत् भावो नाम धात्वर्थः, धात्वर्थः केवलशुद्धो भाव इत्यभिधीयते इति मीमांसाग्रन्थेषु प्रसिद्धे। अत्र धात्वर्थः एव, धात्वर्थः कः? व्यापारः। तस्मात् व्यापारमेव बोधयति तुमुन् प्रत्ययोऽपि। सिद्धावस्थापन्नः भावः न, असत्त्वभूतः भावः एव एषः। यथा तिङन्तेन असत्त्वभूतः भावः उच्यते व्यापारः, अत्रापि असत्त्वभूत एव, तत्र सत्त्वभूतत्वं नास्ति। सत्त्वभूतभावः भावेति सूत्रे विधीयते। तस्मात् भावः इत्युक्ते अत्र धात्वर्थव्यापारः, धात्वर्थव्यापारमेव बोधयति तुमुन् प्रत्ययोऽपि। तस्मात् पठितुम् इत्यस्य कः अर्थः सम्पन्नः? पठनक्रिया इत्यर्थः सम्पन्नः। पठनक्रियाम् इच्छति इत्यर्थः विद्यते। पठितुम् इच्छति इत्यर्थे इत्युक्ते पठनक्रियाम् इच्छति इत्यर्थः। पठनक्रियाम् इच्छति इत्यर्थे सन् प्रत्ययो भवति। तावदेव न। इदानीं पश्यन्तु, इषि कर्मणः इति उक्तम् आदौ। पठनम् इच्छति इत्युक्ते कर्म सम्यक् प्रतीयते, तदेव पठितुम् इच्छति इति शब्देन उक्तम्। एवञ्च पठनस्य इषि कर्मत्वं सिद्धम्। इषि कर्मणः धातोः पठ धातोः सन् प्रत्ययो भवति इति वक्तव्यम्। तर्हि इषिणा समानकर्तकादित्यपि अस्ति। इषेः इच्छति व्यापारे यः कर्ता अस्ति स एव कर्ता भवेत्, तत्समानकर्तृकः अयं धातुः भवेत्। तस्मात् धातोः सन् प्रत्ययो भवति। इषि कर्मापि यः धातुः इषिणा समानकर्तृकश्च तस्मात् धातुः। यदा चैत्रः लिखामः, चैत्रः पठितुम् इच्छति, चैत्रः पठनम् इच्छति इत्यर्थः। तद् इच्छति क्रियायां चैत्रस्य कर्तृत्वं, तद् कर्मीभूतपठनं यदस्ति पठनव्यापारः, तस्मिन् व्यापारेऽपि चैत्रैव कर्ता इति कृत्वा उभयोः समानकर्तृकत्वं सिद्धम्। एवञ्च इच्छतिना समानकर्तृकः अयं धातुः। तस्मात् धातोः इषि कर्मभूतात् सन् प्रत्ययः भवति। अतः पठ् सन् इत्यस्ति। पठ् सन् इत्यस्ति। नकारस्य इत्संज्ञा तस्य लोपः, पठ् स इत्यस्ति। इदानीं पठ स इत्यत्र
सनाद्यन्ता धातवः इति धातुसंज्ञा वर्तते। सनाद्यन्ता धातवः इति सूत्रं पठितं। सनादिः प्रत्ययः यस्माद् विहितः तदादि तदन्तः। प्रत्ययग्रहणे यस्मात् सविहितः तदादेस्तदन्तस्य ग्रहणम्। सनादयः प्रत्ययाः येभ्यः विहिताः तदादेः तदन्तस्य ग्रहणं प्रत्ययग्रहणपरिभाषया। तस्मात् सनाद्यन्ताः ये धातवः सन्ति, सनाद्यन्ता ये सन्ति ते धातवः भवन्ति, धातुसंज्ञा भवति। सन् प्रत्ययान्तस्यापि इदानीं धातुसंज्ञा वर्तते। पठ् स इत्यस्य धातुसंज्ञा वर्तते। इदानीं अस्मात् लकारादीनाम् उत्पत्तिर्भवति। लट् लकारः उत्पादनीयः अस्ति। किञ्चित् परिनिश्चितत्वं सम्पादनीयमत्र। पठ् स इत्यत्रैव प्रक्रिया वर्तते। इदानीं द्वित्वप्रकरणं किञ्चित् द्रष्टव्यम् अस्माभिः। एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य नन्द्रा संयोगादयः पूर्वोऽभ्यासः उभे अभ्यस्तं जक्षित्यादेश्यत् इत्येवं क्रमेण अलिखितात्वर्णभ्यासस्य सन्न्यगोः इत्येवं क्रमेण सूत्राणि पठ्यन्ते। द्वित्वप्रकरणं षष्ठाध्यायस्य प्रथमपादः। तत् सन्न्यगोः इति सूत्रं वर्तते। सन्न्यगोः मया किञ्चित् तत्र सूत्रक्रमम् अनन्तरं पश्यामः। सन्न्यगोः इत्यस्ति सूत्रम्। इदं सूत्रमपि प्रायः पठितं स्यात् इति मन्ये। यतोहि जुगुप्सते इत्यत्र द्वित्वं कर्तव्यमेव। सन्न्यगोः षष्ठी विवचनं। संश्च यञ्च सन्न्यगौ तयोः सन्न्यगोः। प्रत्ययग्रहणे यस्मात् सविहितः तदादेः तदन्तस्य ग्रहणम् इति परिभाषया सन्नन्तस्य यङन्तस्य इति लभ्यते। सन्नन्तस्य यङन्तस्य च द्वे स्तः, द्वे उच्चारणे स्तः इत्यर्थः। तत्रापि परिभाषासूत्रं स्वीकर्तव्यम्। एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य इति सूत्रं स्वीकर्तव्यम्। सन्नन्तस्य यङन्तस्य च प्रथमस्य एकाचः द्वे स्तः आदिभूतावचः परस्य द्वितीयस्य इत्येवं व्यवस्था। तत्सर्वं पुनरपि न विव्रियते। अतः इदानीं सन्नन्तमस्ति। पठ् स। तत्र मया किञ्चित् अग्रे उक्तं, किञ्चित् पूर्वत्रैव अन्यत् कार्यान्तरं वर्तते। सन् इति वर्तते खलु, तत् किं सः प्रत्ययः अस्ति, धातोर्विहितः वर्तते सन् प्रत्ययः। धातोः प्रत्ययः विधीयते चेत् तस्य संज्ञाद्वयं वर्तते। सार्वधातुकं किञ्चित् सार्वधातुकम् आर्धधातुकं शेषः। किञ्चिद्भ्यः अन्यः एषः धातोः इत्यधिकारे उक्तः। तस्मात् आर्धधातुकसंज्ञा भवति। तत्र आर्धधातुकं शेषः इति सूत्रम्। किमुक्तं तत्र? शेषः शेषः नाम उक्तादन्यः। सार्वधातुकम् उक्तं किञ्चित् सार्वधातुकमिति, शेषः आर्धधातुकम्। किञ्चित् सार्वधातुकम् इत्यत्र किमुक्तं? धात्वधिकारोक्ताः किङः शितस्य धात्वधिकारोक्ताः सार्वधातुकसंज्ञा स्युः इत्युक्तम्। तदन्यः शेषः। तदन्यः इत्युक्ते तत्रापि धातोः इति विहिताः इति उक्तम्। धातोरिति विहिताः, धातुशब्दम् आश्रित्य उच्चार्य विहिताः अथवा धातोर्विहिताः ये प्रत्ययाः सन्ति किञ्चिद्भ्यः अन्ये प्रत्ययाः, ते प्रत्ययाः आर्धधातुकसंज्ञाः स्युः इति सूत्रार्थः। तद् आर्धधातुकं शेषः इत्यत्र लिखितः अस्ति। अत एव सूत्रे धातोः इति ग्रहणं कृतं वर्तते। तत्र समानकर्तकादिति पदं वर्तते। समानकर्तकादिति, समानकर्तकादित्यस्य कः अर्थः? समानः कर्ता यस्य सः समानकर्तृकः।
कर्ता कर्ता इत्युक्ते व्यापारस्य आश्रयः कर्ता। तस्मात् समानः कर्ता यस्य इत्युक्ते अन्यपदार्थः कः भवति? अयं बहुव्रीहिः। अन्यपदार्थः अवश्यं धातुरेव भवेत्। तस्मात् समानकर्तृकादिति पदादेव एतत् पदमर्यादया एव धातोः इति लभ्यते। समानकर्तृका धातुः, अन्यपदार्थः धातुः इति लभ्यते, धातोः इति लभ्यते। तर्हि धातोः इति किमर्थम् उक्तम्? समानकर्तृकादिति पदेनैव धातोः इति लब्धे पुनः धातोः इति ग्रहणं कृतं किमर्थम्? तदेव एतदेव प्रयोजनं, तस्य आर्धधातुकसंज्ञा यथा स्यादिति। आर्धधातुकसंज्ञा धातोः इति विहितस्य खलु आर्धधातुकसंज्ञा अस्ति। तस्मात् धातुसंशब्दनेन अयं सन् प्रत्ययः विधीयते। अतः धातोरिति विहितत्वात् सन् प्रत्ययस्य आर्धधातुकसंज्ञा भवति। प्रथमः यः सन् प्रत्ययः अस्ति गुप्तिद्भ्यः सन् इति, तत्र सन् प्रत्ययस्य आर्धधातुकसंज्ञा नास्ति। कुतः? धातोः इति न विहितः, गुप्तिद्भ्यः सन् इत्युक्तम्, किन्तु धातोः इति उच्चार्य तत्र सन् प्रत्ययः, सः सन् प्रत्ययः न विहितः। तस्मात् तस्य आर्धधातुकसंज्ञा नास्ति। अस्य तु धातोः इति विहितत्वात् आर्धधातुकसंज्ञा वर्तते, किञ्चिद्भ्यः भिन्नत्वात्। अतः सन् प्रत्ययस्य इदानीम् आर्धधातुकसंज्ञा अस्ति। आर्धधातुकसंज्ञायां किं फलम् इति चेत् आर्धधातुकस्येड्बलादेः इति। वलादेः आर्धधातुकस्य एडागमः भवति। तदा सनः प्रकृतिभूतः धातुः परीक्षणीयः अस्ति। प्रकृतिभूतः धातुः परीक्षणीयः, एडागमविचारः तत्र बहु सूक्ष्मेक्षिका अपेक्षते, बहु जागरूकतया भाव्यम्। निजन्तेषु एषः क्लेशः नास्ति। निच् प्रत्ययः तस्य बलादित्वं नास्ति, इट् प्रसङ्गो नास्ति। यदा निच् प्रत्ययः क्रियते अनेकात् धातुः सम्पद्यते इत्यतः निषेधः न भवति, सर्वत्र एडागमः भवति। किन्तु सन्नन्ते क्लेशो वर्तते। कः क्लेशः इत्युक्ते सनः वलादित्वमस्ति, आर्धधातुकत्वञ्च अस्ति। तस्मात् इतः प्रसङ्गः अस्ति, एडागमस्य प्रसङ्गः अस्ति। तदा धातुः परीक्षणीयः। पठ् इति धातुर्वर्तते, सः सेट् चेत् सनः एडागमो भवति, सः अनिट् चेत् सनः एडागमो न भवति। केचन सेटः धातवः सन्ति, ये सेटो धातवः सन्ति तेभ्यः सर्वेभ्यः परस्य सनः एडागमो भवति इति न अर्थः। पठ् धातुः सेट् अस्ति, अतः सन् प्रत्ययस्य एडागमो भवति। तत्र सन् प्रत्यय आदेः वलादेः आर्धधातुकस्य इत्युक्तत्वात् सनः आद्यवयवो भवति। ततश्च किं जातम्? पठ् ईसा इति भवति। किन्तु भू इति धातुर्वर्तते, भूधातुः सेट्, भूसत्तायाम् उदात्तः परस्मैपदी इत्युक्तत्वात् उदात्तः, ये उदात्ताः धातवः भवन्ति ते सेटः भवन्ति इति सामान्यो नियमः। अनुदात्ताः ये भवन्ति ते अनिटो भवन्ति इति सामान्यो नियमः। एकाचोपदेशे रुदात्तात् इन्निषेधो भवति। परन्तु पठ् धातुः अत्र उदात्तः वर्तते, तस्मात् सः सेट्। अतः सामान्यतः अयं सेट् वा अनिट् वा इति परीक्षितुं लुट्लकारस्य रूपं किञ्चित् द्रष्टव्यम्। अयं नियमः, अयं नियमो न सामान्यतः एवं द्रष्टुं शक्यते इति किञ्चित् परिचयात्मकनियमः एषः। लुट्लकारे एडागमः दृश्यते चेत् अयं सेट् धातुः इति सामान्यतो निर्णयितुं शक्यते। अपवादाः सन्ति तस्यापि। इदानीं पठ् स इत्यत्र पठ् धातुः सेट्, संशयः नास्ति। तस्मात् पठ् धातोः परस्य अर्धधातुकस्य सनः एडागमो भवति। पठ् इषा। भूधातुः सेट्, किन्तु भूधातोः परस्य सनः एडागमो न भवति, बुभूषति इति रूपं भवति। तत्र भूधातोः सन्प्रत्ययः बुभूषति, तत्र एडागमो नास्ति, तत्र काचित् अन्या एव व्यवस्था वर्तते। तद् अहम् अनन्तरं कथयिष्यामि। प्रकृते पठ् इष इति जाते इदानीं
संयमो इति मया अर्धम् उक्तं खलु पूर्वं तद् इदानीं स्वीकर्तव्यम् सन्नन्तस्य यगन्तस्य च प्रथमस्य एकाचः द्वेस्तः आदिभूतादिकः परस्य तु द्वितीयस्य प्रकृते सन्नन्तं किं पठ ईश इति सन्नन्तम् इदानीम् अनेके अचः वर्तन्ते पठ इत्यत्र एकः अच्चस्ति अत्रापि एकः अच्चस्ति अत्रापि एकः अस्ति तत् कस्य इदानीं द्वित्वं भवति सम्पूर्णस्य भवति वा इति चेत् अत्र अनेकाचः प्रथमस्य एकाचः भवति प्रथमस्य एकाचः अत्र द्वित्वं भवति तदा जातुं पठ पठ ईशा इति भवति पठ पठ ईशा इदानीं पूर्वम् अभ्यासकार्यं ज्ञायते पूर्वं दशगणी पठिता निच्प्रत्ययोपि पठितः इति कृत्वा अभ्यासकार्यं ज्ञायते पूर्वोऽभ्यास इति अभ्यासज्ञा हलादिशेषः ह्रस्वः अभ्यासे चर्चा एतत् सर्वं क्रियते तपस्य किं रूपं सिद्धं प पठ इ सा इत्यस्ति इदानीम् आदौ अद्य सूत्रस्य व्याख्यानं कर्तुं किञ्चित् रूपं प्रदर्शनीयम् इत्येव मम यत्नः प पठ इस इति जातं तदा संयतः इति एकं सूत्रम् इदमपि सूत्रं पूर्वत्रैव पठितं शनिपरे अभ्यासस्य अतः इत्स्यात् इकारादेशः स्यात् प इत्यत्र अकारस्य स्थाने इकारादेशः इति पी पठ इस इत्यस्ति पी पठ इस इत्यत्र अयं सकारः सन् प्रत्ययस्य सकारः सन् इति प्रत्ययः खलु प्रत्ययस्य अवयवः सकारः तत्र इकारात् परः वर्तते इनः परः अस्ति आदेशप्रत्ययोः इति सूत्रं स्मर्तव्यम् इन्कवर्गाभ्यां परस्य अपदान्तस्य आदेशः प्रत्ययावयवश्च यः सः तस्य मूर्धन्यादेशः स्यात् इत्युक्तम् अत्र इणः परत्वं वर्तते इकारः इण् अस्ति ततः परः अस्ति प्रत्ययस्य सकारः तस्य अपदान्तस्य ष्ठः मूर्धन्यादेशो भवति तदा पी पा छि ष इति प्रकृतिभागः निष्पन्नः इतः परं सनाद्यन्ता धातवः इति धातुसंज्ञा वर्तते पिपठिष इत्यस्य ततः लट्लकारः लटः स्थाने लस्य स्थाने तिप्रत्ययः किञ्चित् सार्वधातुकं कर्ते भवति इत्यादौ यथा प्रक्रिया उत ततः परमेव दशलकाराः भवन्ति दशसु लकारेषु रूपाणि भवन्ति पिपठिष ति इत्यस्ति मध्ये विकरणप्रत्ययः भवति शब्दिकरणप्रत्ययः अनुबन्धलोपे सति अ इति अवशिष्यते पिपठिष अति अयं विशेषः अस्ति अत्र पररूपं कर्तव्यम् अथो गुणे अपदान्तादकारात् गुणे परतः पररूपमेकादेशः स्यात् इति पिपठिषति इति एकं रूपं सिद्ध्यति किञ्चिदिव पुस्तकम् अवलोकयामः दलप्रयोजनानि सन्ति पुस्तके पश्यन्तु सूत्रार्थं पश्यन्तु इशिकर्मणः इशिना एककर्तृकात् धातोः सन् प्रत्ययः वा स्यात् इच्छायाम् चेत् धातोर्विहितत्वात् इह सनः आर्धधातुकत्वम् विचारः उक्तः धातोः इति परमस्ति इत्यतः धातोर्विहितत्वम् आयाति अतः सनः आर्धधातुकसंज्ञा भवति आर्धधातुकसंज्ञायाः किं फलम् इडागमः फलम् इति उक्तम् अतः इति ततो द्वित्वं सन्यतः इति इत्थं पठितुम् इच्छति विपठिष्यति इति रूपं सिद्धम् इदानीं कर्मभूतादिति खलु उक्तम् धातोः कर्मणः कर्मभूतात् इति उक्तम् कर्मभूतात् धातोः सन् प्रत्ययः कस्य कर्म इति चेत् इच्छति क्रियायां यत् कर्म तस्मात् धातोः सन् प्रत्ययो भवति
पठितुमिच्छति इति पठनं कर्म, इच्छति क्रियायाम्, अतः पठधातोः सन् भवति इति उक्तम्। कर्मणः इति किमर्थम् उक्तम् इति चेत् कारकान्तरं न भवेत्। इच्छति क्रियायां यत् कर्म अस्ति तस्मादेव धातोः कर्मभूतादेव भवेत्। यथा गमनेन इच्छति इत्यस्ति, प्रत्युदाहरणं दत्तमस्ति। गमनेन इच्छति इति गमनं करणत्वेन विवक्षितं क्वचित्। गमनेन इच्छति इति तत्र सन्प्रत्ययः न भवेत्, वाक्यमेव तत्र, अतः कर्मणः इत्युक्तम्। पठितुम् इच्छति पठति, गन्तुम् इच्छति जिगमिषति। अनन्तरं समानकर्तृकादिति वर्तते, इदं बहु मुख्यमस्ति। समानकर्तृकात्, समानकर्तृकादित्यस्य समानः कर्ता यस्य सः समानकर्तृकः तस्मात् धातोः केन समानकर्ता इत्युक्ते इषिणा समानः कर्ता। इषि धातोः यः कर्ता स एव कर्ता यस्य धातोः इच्छति क्रियायां कर्मभूतः धातुः तस्मात् धातोः सन् भवति इति उक्तम्। किमर्थम् एवमुच्यते इति चेत् पठितुम् इच्छति कः? चैत्रः पठितुम् इच्छति। चैत्रः इति प्रदर्शितं मया पूर्वं। चैत्रः पठितुम् इच्छति। पठनक्रियायाः कर्ता अपि चैत्रः, इच्छति क्रियायां कर्ता अपि चैत्र एव। इत्युक्ते उभयोः क्रिययोः, कर्मभूतक्रियाया अस्ति इच्छति क्रियाया अस्ति, तयोः उभयोः क्रिययोः कर्ता एक एव भवेत्, तदा एव सन् प्रत्ययो भवति। तदा इदानीं प्रत्युदाहरणं दत्तमस्ति। शिष्याः पठन्तु इति इच्छति गुरुः, गुरुः सर्वदा इच्छति शिष्याः पठन्तु इति, परन्तु शिष्या एव इच्छेयुः। शिष्याः पठन्तु इति इच्छति गुरुः, तदा कर्तृत्वं भिन्नं भिन्नं वर्तते। इच्छति क्रियायां कर्ता गुरुः, पठनक्रियायां कर्तारौ भवन्ति शिष्याः, तस्मात् समानकर्तृकत्वं नास्ति। इच्छति क्रियायां यः कर्ता स एव कर्ता पठनक्रियायां नास्ति इति कृत्वा समानकर्तृकत्वाभावात् तत्र सन् प्रत्ययो भवति। स्वयमेव इच्छति चेत्, इत्युक्ते स्वकर्तृक इच्छति क्रियायां यः कर्ता अस्ति स एव कर्ता स्वकर्तृकात् इति धातोः, स्वकर्तृक इच्छायां कर्मभूतात् धातोः स्वकर्तृका क्रियावाचकात् सन् प्रत्ययो भवति इत्यर्थः। पठितुमिच्छति, चैत्रः पठितुमिच्छति, चैत्र इच्छति क्रियायां तस्य कर्तृत्वं, तस्यैव पठनक्रियायां कर्तृत्वं, तस्मात् समानकर्तृकादेव भवति। अनन्तरं वाग्ग्रहणाभावे वाग्ग्रहणात् पक्षे वाक्यमपि, इदं तु उक्तमेव। वा इति वर्तते अत्र, तस्मात् वाक्यमपि साधु पठितुमिच्छति। अन्यथा वृत्तिः नित्यं भवति इत्युक्ते पिपठिष्यति इत्येव प्रयोगः कर्तव्यः स्यात् सर्वदा। वाक्यस्य प्राप्तौ, प्रयोगे प्राप्ते बाधित्वा सन् प्रत्ययो भवति इति वक्तव्यं स्यात्। तस्मात् वाक्यस्य प्रयोगे एव निवर्तेत, अतः वाग्ग्रहणं कृतं वाक्यस्य प्रयोगः। एतत् स्पष्टार्थम् इत्येव उच्यते मया। वृत्तेः सामर्थ्यं यदा विवक्ष्यते तदा तु एकार्थीभावसामर्थ्यं, तदा वृत्तिः भवति पिपठिष्यति इति। यदा सामर्थ्यं नास्ति, व्यपेक्षा सामर्थ्यं विषयते, तदा पठितुम् इच्छति इत्येवं प्रयोगस्सिद्ध्यति, तदेव वाग्ग्रहणेन स्पष्टयति सूत्रकारः। एतावत् अस्य सूत्रस्य विवरणम्। अनन्तरं द्वितीयः धातुः स्वीक्रियते। ततः पूर्वम् अत्रैव रूपाणि कथं भवन्ति इति पश्यामः। अद्य किञ्चित् आरम्भदिनमिति कृत्वा मम काचित् भीतिः आसीत् भवतां कृते पाठनाय। सज्जता किञ्चित् मया कृता, मम गृहे एव एषा व्यवस्था कृता वर्तते इदानीम् अद्यैव, किञ्चित् इतस्ततः जायेत। श्वः प्रभृति सम्यक् भवति इति अहं विश्वसिमि। पश्यामः। धन्यवादः सर्वेभ्यः। कोऽपि क्लेशः अस्ति चेत् सूचयन्तु।
हरि ओम् श्रूयते? आम् श्रूयते गुरुजी श्रूयते। महोदयाः किमपि भवत्पक्षतः किमपि अस्ति चेत् वदन्तु। आम् गुरुजी सम्प्रति न सम्यगेव अस्ति, बहु सम्यक् अस्ति गुरुजी। पाठने क्रमे किञ्चित् व्यत्यासः स्यात्, मम किञ्चित् सम्भ्रमवशात् श्वः प्रभृति समीकर्तुं यतिष्ये। सुखदेवभट्टाः। आम् गुरुजी सम्यक् अस्ति, गुरुजी सम्यक् अस्ति, हा हा बहु सम्यक् अस्ति। हा स्तुतिः इत्युक्ते वस्तुस्थितिः एव वक्तव्या। आम् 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 हम्म। अस्तु, अद्य मङ्गलं कुर्मः तर्हि। आम् आम् सन् इत्यत्र सकारोत्तरवर्ति अकारस्यापि लोपः भवति वा? जी। किमिते? सन् प्रत्ययस्य नकारस्य सन् इत्यत्र नकारस्य लोपः भवति, एवमेव सकारोत्तरवर्ति अकारस्यापि लोपः भवति वा? अकारस्य लोपः न। सकारोत्तरवर्ति अकारस्य सत्यं सत्यं, तत्र पररूपं कृतं खलु, पिपठिषा इति आसीत्, पिपठिषा इति। आर्धधातुकप्रत्ययपरतः अकारस्य लोपः भवति। आमाम् शब्दविकरणप्रत्ययः कृतः चेत् तत्र लोपः नास्ति, अतो लोपः इति लोपो नास्ति। आम् अतो गुणे इति पररूपं भवति। प्रश्नः मया अवगतः इति अहं चिन्तयामि, उत्तरमपि मया उक्तं तदेव आम् विवक्षितुं। सत्यं सत्यं। हा, आम् यथेष्टं प्रश्नाः भवितुम् अर्हन्ति, चिन्ता नास्ति। यदि ज्ञायते तदा एव उच्यते, नो चेत् दृष्ट्वा उच्यते। तर्हि मङ्गलं भवतु। श्रौत्रार्हन्ति चणैर्गुण्डैर्महर्षिभिरहर्दिवं तोष्टूयमानस्य गुणो विभुर्विजेते तराम्। धन्यवादः, श्वः मिलामः।